అందరికీ శుభోదయం. నా పేరు తనుష్. మా అమ్మగారు మా అమ్మగారి పేరు యశ్వంతి. మా నాన్నగారి పేరు శివకృష్ణ. మా గురుగారి పేరు మల్లీశ్వరి మ్యామ్. నేను ఈరోజు శ్రద్ధాత్రయ విభాగ యోగం చెప్పబోతున్నాను. ఓం శ్రీకృష్ణాయ పరమాత్మనే నమః. శ్రీమద్భగవద్గీత అథ సప్తదశోऽధ్యాయः. శ్రద్ధాత్రయ విభాగ యోగः. अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषः यो यच्छ्रद्धः स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपोजनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान्। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्याः आहाराः सात्विकप्रियाः कट्वाम्लवनात्युष्णा तीक्ष्णरूक्षविदाहिनः आहारा राजसश्चेष्टाः दुःखशोकामयप्रदाः यातयामं गतरसं पूतिपर्युषितं चेत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम्। अफलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो य युज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः। अभिसन्धाय तु फलं दम्भार्थमपि च यत् युज्यते भरतश्रेष्ठ तयज्ञं विद्धि राजसं। विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचिक्षते। देवद्विजगुरुप्राज्ञा पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं चेत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। मनःप्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते। श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते। सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते ततिह प्रोक्तं राजसं चलमध्रुवं। यत्तु प्रत्युपकारार्थं मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतं दातव्यमिति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं श्रुतं। यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंश्रुतम्। ओम अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम्। ॐ तत्सदिति निर्देशः ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणस्तेन वेदाश्च यज्ञाश्च वीताः पुरा तस्मादोमित्युदाहृत्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनभिसन्धाय फलं यज्ञतपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते। प्रशस्ते कर्मणि तथा सच्छब्दः पार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते। अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं चेत् न सदित्युच्यते पार्थ न च तत्प्रेत्यनो इह।
ఓం తత్సదితి శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే శ్రద్ధాత్రయ విభాగయోగో నామ సప్తదశోऽధ్యాయः. జయ గురుదత్త ధనుష్. జయ గురుదత్తమ్మ. ఎక్కడెక్కడ మిస్ అయింది చెప్పగలవా? మ్యామ్, ఫస్ట్లో నేను 18th అయిపోయాక డైరెక్ట్గా 21కి వెళ్ళిపోయాను. అప్పుడు మళ్ళీ 19th దగ్గరకు వచ్చాను. ఆ, నాకు తెలిసి అంతే. అంతే. ఓకే. అంతే, బాగా వచ్చింది ధనుష్. బాగా చెప్పావు. అదొక్కటే కొంచెం మిస్ అయింది, మిస్ కాకూడదు మరి. ఎక్కడ ఆలోచన ఏమైనా పక్కకు వచ్చి అయ్యిందో ఏమో మరి, అదొక్కటే మిస్ అయిందమ్మా, అంతే. అదొకటి కొంచెం చూసుకో, మళ్ళీ సవరించుకున్నాం. జై ఓకే గురుదత్త మ్యామ్. ధనుష్, వెరీ గుడ్ మా. జయ గురుదత్తమ్మ.